जगन्नाथयते नमो नमः। ॐ बलभद्र जगन्नाथ भामृते नमो नमः। ॐ गणं सिंहासनास्तनुः सर्वालङ्कार नवघनरुचिरं चाग्रोहुजिनः भद्राय बमहागिरथ चरणयुक्तं ब्रह्मरुद्रेन्द्र सेव्यं देवानां सारमिशं स्वजन परिवृतं श्री ब्रह्मदारु स्मरामि। ॐ श्रीदारु ब्रह्म स्मरामि। ॐ श्रीदारु ब्रह्म स्मरामि। ॐ बलभद्र जगन्नाथः सुभद्रासुः सुदर्शनः दारुमूर्ति स्वरूपायुः चतुर्धामूर्ते नमो नमः। ॐ चतुर्धामूर्ते नमो नमः। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विद्यानगम्यं वन्दे विष्णुः भूमयहरं सर्वलोकायकनाथं सर्वलोकायकनाथं। ज ब्रह्मा वरुण मरुतं स्तुतन्ति देवैः गवै च सङ्गपरिषतिः ध्यायन्ति जो सामगाः यस्यान्तं न विदुसुरसुरगणः तस्मै श्रीगुरुवे नमः। तस्मै श्रीगुरुवे नमः। ॐ गङ्गेश्च यमुने चैव गोदावरी सरस्वती गङ्गा गङ्गा नर्मदे सिन्धु कावेरी जले अस्मिन् सन्निधिं कुरु कुरुक्षेत्रे गया गङ्गा। ତୁମରି ନାଁରେ ସକାଳ।